ओम श्री गुरुभ्यो नमः श्री महागणाधिपतये नमः द्वादशार्य सूर्यस्तुतिः उद्यन्नद्यविवस्वानारोहन्नुत्तरां दिवं देवः रुद्रो यं नम सूर्यो हरिमानं चाशु नाशयतु निमिषार्धेनेकेन द्वेजशते द्वे सहस्रे द्वे क्रममाणयोजनानां नमोऽस्तुते नलुविनाथाय कर्मज्ञानखरसकं मनश्च जीवयति विश्वसर्गाय द्वादशधायो विचरति सद्वादशमूर्तिरस्तु मोदाय त्वं हि यजुरुक्सामः त्वमागमस्त्वं षट्कारः त्वं विश्वं त्वं हंसः त्वं भानो परमहंसश्च शिवरूपाज्ञानमहं त्वत्तो मुक्तिं जनार्दनाकारात् सिखिरूपादैश्वर्यं त्वत्तश्चारोग्यमिच्छामि त्वचिदोषा दृशिदोषा हृदि दोषायेऽखिलेन्द्रियजदोषाः तान् पूषाहतदोषः किञ्चिद्रोषाग्निना दहतु धर्मार्थकाममोक्षप्रतिरोधानुग्रतापवेदकरान् बन्दीकृतेन्द्रियगणान् गदां निखण्डयति छन्दांसुः येन विनेदन्ति निरं जगदेत्यग्रसति चरमचरमखिलम् द्रुतबोधं तन्नलिनी भर्तारं हर्तारमापदामीडे यस्य सहस्राधीशो रभीसुलेशो हिमांसुबिम्बगतः भासयति नक्तमखिलं भेदयति विपद्गणानरुणः तिमिरमिव नेत्रतिमिरं पटलमिवाशेषरोगपटलं नः काशमिवाधुनिकायं कालपितारोगयुक्ततां हरतात् वाताश्मरीगदार्षस्त्वग्दोषमहोदर प्रमेहांश्च ग्रहणी भगन्दराख्या महतीस्त्वं मेरुदोहंसि त्वं माता त्वं शरणं त्वं धाता त्वं धनं त्वमाचार्यः त्वं त्राता त्वं हर्ता विपदामर्क प्रसीदमनधानो नित्यार्या द्वादशकम् सान्दस्य पुरो नभस्तलात् पतितम् पठताम् भाग्यसमृद्धिः समस्तरोगक्षयश्च स्यात् समस्तरोगक्षयश्च स्यात् इति द्वादशार्यसूर्यस्तुतिः।